मध्ये तयोश्च मणिमया पल्लवशाखा प्रसूनपक्ष्मलितां कल्पानोकहवाटीं कलये मकरन्दपङ्किलावालम् तत्र मधुमाधवश्री तरुणेभ्यां तरलदृश्चकोराभ्याम् आलिङ्गितोऽवतान्माम् अनिशं प्रदमार्तुरात्तपुष्पास्त्रः नमत तदुत्तरभागे नाकिपथोल्लङ्घ्य शृङ्गसङ्घातं सीसाकृतिं तुरीयं सितकिरणालोकनिर्मलं सालं सालद्वयान्तराळे सरलालिकपोतु चाटु सुभगायां सन्तानवाटिकायां सक्तं चेतोस्तु सततमस्माकं तत्र तपनातिरूक्षः साम्राज्ञी चरणसान्द्रितस्वान्तः शुकश्रीशुचिश्रीसहितो ग्रीष्मार्तुर्दिशतु कीर्तिमाकल्पम् उत्तरसीमनि तस्योन्नता शिखरोत्कम्पिहाटकपताकः प्रकटयतु पञ्चमोऽन्नः प्राकारः कुशलमारकूटमयः प्राकारयोश्च मध्ये पल्लवितान्यभृन्तपञ्चमोन्मेष हरिचन्दनध्रुवाटी हरतादामूलमस्मदनुतापम् तत्र नभश्रीमुख्यैः तरुणीवर्गः समान्वितः परितः वज्राट्टहासमुखरो वाञ्छापूर्तिं तनोतु वर्षर्तुः मारुतयोजनदूरे महनीयस्तस्य चोत्तरभागे भद्रं कृशिष्टषष्ठः प्राकारः पञ्चलोहधातुमयः अनयोर्मध्ये सन्ततम् अङ्कुरदिव्यकुसुमगन्धायां मन्दारवाटिकायां मानसमङ्गीकरोतु मे विहृतिम्।